श्रीनारायण कृतं शिवस्तवः तारकासुरसन्त्रास दावानल समावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परम् सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मंगलम नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसार भयातुरः त एव धन्या मान्याश्च धरणी मंडले मुहुः ये स्मरन्ति महादेव मुमालिंगित विग्रहम् अहो महदिदं भाग्यं सौभाग्य निधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः शशाङ्करद्वारविचारसागरः न शाम्भवानाम शुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रास दावानल समावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परम् सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मंगलम नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसार भयातुरः त एव धन्या मान्याश्च धरणी मंडले मुहुः ये स्मरन्ति महादेव मुमालिंगित विग्रहम् अहो महदिदं भाग्यं सौभाग्य निधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं
शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्तेभसमोहकोटयः तद्वारपालाय नमो नमो नमः शशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकला सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रास दावानलसमावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम् अहो महदिदं भाग्यं सौभाग्यनिधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेवपदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्तेभसमोहकोटयः तद्वारपालाय नमो नमो नमः शशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकला सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रास दावानलसमावृताः
शिव नाम सुधा सार है शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम् अहो महदिदं भाग्यं सौभाग्यनिधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेवपदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः शशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधुसूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रास दावानलसमावृताः शिवनाम सुधासारः शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम् अहो महदिदं भाग्यं सौभाग्यनिधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेवपदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो
यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः। शशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां। त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम्। अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः। स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः। सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं। कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधुसूते मुहुः। इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः। तारकासुरसन्त्रास दावानलसमावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना। कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परम्। सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः। प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः। त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम्। अहो महदिदं भाग्यं सौभाग्यनिधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः। महादेव पदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा। हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः। ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः। यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः। शशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां। त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम्। अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः। स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः। सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं। कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधुसूते मुहुः। इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः। तारकासुरसन्त्रास दावानलसमावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना। कथ स्मृतो महादेवः
संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मंगलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसार भयातुरः त एव धन्या मान्याश्च धरणी मंडले मुहुः ये स्मरन्ति महादेव मुमालिंगित विग्रहम् अहो महदिदं भाग्यं सौभाग्य निधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्तेभसमोहकोटयः तद्वारपालाय नमो नमो नमः शशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रास दावानलसमावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मंगलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसार भयातुरः त एव धन्या मान्याश्च धरणी मंडले मुहुः ये स्मरन्ति महादेव मुमालिंगित विग्रहम् अहो महदिदं भाग्यं सौभाग्य निधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्तेभसमोहकोटयः तद्वारपालाय नमो नमो नमः
सशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकला सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रास दावानलसमावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम् अहो महदिदं भाग्यं सौभाग्यनिधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः शशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकला सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रास दावानलसमावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं
सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः। प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः। त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम्। अहो महदिदं भाग्यं सौभाग्यनिधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः। महादेवपदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा। हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः। ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः। यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः। शशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां। त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम्। अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः। स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः। सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं। कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः। इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः। तारकासुरसन्त्रास दावानलसमावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना। कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परम्। सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः। प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः। त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम्। अहो महदिदं भाग्यं सौभाग्यनिधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः। महादेवपदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा। हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः। ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः। यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः। शशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित्
ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रास दावानलसमावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम् अहो महदिदं भाग्यं सौभाग्यनिधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेवपदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः शशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रास दावानलसमावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः
करोति मंगलम नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसार भयातुरः त एव धन्या मान्याश्च धरणी मंडले मुहुः ये स्मरन्ति महादेव मुमालिंगित विग्रहम् अहो महदिदं भाग्यं सौभाग्य निधिरेव नः गौरी धवोधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृंगमंगम सुमंगलम तनूत्तमांगमुत्तंगम मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः शशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रास दावानल समावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मंगलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसार भयातुरः त एव धन्या मान्याश्च धरणी मंडले मुहुः ये स्मरन्ति महादेव मुमालिंगित विग्रहम् अहो महदिदं भाग्यं सौभाग्य निधिरेव नः गौरी धवोधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृंगमंगम सुमंगलम तनूत्तमांगमुत्तंगम मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः शशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन्
मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं दैवत सार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रास दावानल समावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम् अहो महदिदं भाग्यं सौभाग्यनिधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः शशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं दैवत सार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रास दावानल समावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव
चरणस्मरणादराः हाराः परमुदारास्ते न संसार भयातुरः त एव धन्या मान्याश्च धरणी मंडले मुहुः ये स्मरन्ति महादेव मुमालिंगित विग्रहम् अहो महदिदं भाग्यं सौभाग्य निधिरेव नः गौरी धवोधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृंगमंगम सुमंगलम तनूत्तमांगमुत्तंगम मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानंद सागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानंदतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्य महोत्सवाः यद्वारगाः तुंगतुरंगकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः शशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रास दावानलसमावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना कथा स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मंगलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसार भयातुरः त एव धन्या मान्याश्च धरणी मंडले मुहुः ये स्मरन्ति महादेव मुमालिंगित विग्रहम् अहो महदिदं भाग्यं सौभाग्य निधिरेव नः गौरी धवोधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृंगमंगम सुमंगलम तनूत्तमांगमुत्तंगम मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानंद सागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानंदतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्य महोत्सवाः यद्वारगाः तुंगतुरंगकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः शशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे
भक्ति ही काचन सापि मेरु सदृशम सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपार धनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवत सार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रास दावानल समावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम् अहो महदिदं भाग्यं सौभाग्यनिधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः शशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपार धनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवत सार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रास दावानल समावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः
त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम् अहो महदिदं भाग्यं सौभाग्यनिधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्तेभसमोहकोटयः तद्वारपालाय नमो नमो नमः सशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रास दावानलसमावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम् अहो महदिदं भाग्यं सौभाग्यनिधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्तेभसमोहकोटयः तद्वारपालाय नमो नमो नमः सशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः
स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः। तारकासुरसन्त्रास दावानलसमावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम् अहो महदिदं भाग्यं सौभाग्यनिधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेवपदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः शशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः। तारकासुरसन्त्रास दावानलसमावृताः शिवनाम सुधासारेः शीतलाः स्मः किलाधुना कथ स्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव
मुमालिंगित विग्रहम। अहो महदिदं भाग्यम सौभाग्य निधिरेव नः। गौरी धवोधुना साधु धारारूपेण संस्मृतः। महादेव पदाम्भोज भृंगमंगम सुमंगलम। तनूत्तमांगमुत्तंगम मुहुः तत्प्रणतं मुदा। हरं परात्परतरं तं महानंद सागरं। स्मृत्वा नत्वापि दृष्ट्वा वा परमानंदतां ययुः। ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं। शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्य महोत्सवाः। यद्वारगाः तुंगतुरंगकोटयो यद्वारिमत्ते भसमोहकोटयः। तद्वारपालाय नमो नमो नमः। शशाङ्करद्वारविचारसागरः। न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां। त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम्। अस्माकं कृतपुण्यसङ्घविभवेः अद्याधुना शङ्करे। भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः। स्मृत्वां तं सकृदप्यपार धनभू सौभाग्यवन्तस्ततः। सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः। सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं। धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं। कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं। तदेतदधुना सुखं किमपि साधु सूते मुहुः। इदेन सुरधेनुभिः मणिनापि कल्पद्रुमेः। सुधानिधि निमज्जनेः अपि तु केवलं ते नमः।